ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् पञ्चदशं दशकम् कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाद्यते पूरुषोऽयम् यदि तु सजति तस्यान् तद्गुणास्तम्भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढम् दिव्यभूषायुधाङ्कम् रुचितुलिततमालम् शीलयेतानुवेलम् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघः प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः पितृसुरगणयाजी कार्मिको यो गृहस्थः स च निपतति काले दक्षिणाथोपगामी मयि निहितमकामम् कर्म तूदक्पथार्थम् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वम् गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहूत्या त्वत्पदाम्भोजभक्तिम् सकलभयविनेत्रीम् सर्वकामोपनेत्रीम् वदसि खलु दृढम् त्वम् तद्विधूया मयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।